शिवं शाश्वतं रामदूतं बलिष्ठं प्रदीप्ताननं वानराणामधीशं गुणानां निधानं वरं वायुपुत्रं मनोवेगवन्तं नमामो वयं त्वाम्। शुभे वत्सले मातृभूमे नमस्ते। त्वमेवासि माता विधात्री धरित्री। सदा भारतं भारतं भव्यवर्षं पुनश्चात्र कर्तुं समर्था भवाम। स्वदेशं स्वधर्मं च पातुं प्रयश्च बलं साहसं धैर्यमाचारशीलम्। विभो देहि चास्मात्कृते त्वं सहर्ष। श्रुतं ब्रह्मचर्यं कलाकौशलं च। अये वीरस्वामिन् वयं प्रेरितास्मः त्वया कर्म कर्तुं स्वदेशाय नित्यम्। सुशक्तं दलं स्यादतो हिन्दुयूनां वयं सेवका निर्भयास्ते भवाम। बजरंग बली की जय। भारत माता की जय।